ॐ सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः इति श्रीमद्भागवतमहापुराणम् अष्टमस्कन्धः अथ अष्टमोऽध्यायः। श्रीशुक उवाच पीते घरे वृषाङ्केने प्रीतास्ते अमरदानवाः ममन्तुस्तरसा सिन्धुं हविर्धानि ततो अभवत् तामग्निहोत्रिं ऋषयो जगृहुर्ब्रह्मवादिनः यज्ञस्य देवयानस्य मेध्याय हविषे नृप तत उच्चैश्रवा नाम हयो अभूच्चन्द्रपाण्डुरः तस्मिन् बलिस्पृहां चक्रे नीन्द्र ईश्वरशिक्षयाम् ततः ऐरावतो नाम वारणेन्द्रो विनिर्गतः दन्तैश्चतुर्भिः श्वेताद्रेः हरन् भगवतो महिं कौस्तुभाख्यमभूद्रत्नं पद्मरागो मगोदधेः तस्मिन् हरिस्पृहां चक्रे वक्षो अलङ्करणे मनो ततो अभवत् पारिजातः सुरलोकविभूषणं पूरयत्यर्तिनो योर्तैः शश्वद्भुवि यथा भवान् ततश्चाप्सरसो जाता निष्ककण्ड्यः सुवाससः रमण्यस्वर्गिनं वल्गो गतिलीलावलोकनैः ततश्चाविरभूत् साक्षात् श्रीरमा भगवत्परा रञ्जयन्ती दिशः कान्त्या विद्युत्सौदामिनी यथा तस्यां चक्रुस्पृहां सर्वे ससुरासुरमानवाः रूपौद्धार्य वर्ण महिमा क्षिप्तचेतसः तस्यासनमानिन्ये महेन्द्रो महदद्भुतं मूर्तिमध्य सरिश्रेष्ठा हेमकुम्भैर्जलं शुचि आभिषेचनिका भूमिः आहरत् सकलौषधीः गावः पञ्चपवित्राणि वसन्तो मधुमाधवौ ऋषयः कल्पयाञ्चक्रुः अभिषेकं यथाविधि जगुर्भद्राणि गन्धर्वा नट्यश्च ननृतुर्जगुः मेघा मृदङ्गपणव मुरजानकगोमुखान् व्यनादयन् शङ्खवेणु वीणास्तु मुलनिस्वनान् ततो अभिशिशिचुर्देवीं श्रियं पद्मकरां सतीं दिगिभाः पूर्णकलशैः सूक्तवाक्यैर्द्विजेरितैः समुद्रः पीतकौशेय वाससे समुपाहरत् वरुणस्रजं वैजयन्तीं मधुना मत्तषट्पदां भूषणानि विचित्राणि विश्वकर्मा प्रजापतिः हारं सरस्वती पद्मम् अजो नागाश्च कुण्डले ततः कृतस्वस्ययनोत्पलस्रजं नधद्भिरेपां परिगृह्य पाणिना चचालवक्त्रं सुकपोलकुण्डलं सौरीडहासं दधति सुशोभनं स्तनद्वयं चातिकृशोधरी समं निरन्तरं चन्दनकुङ्कुमोक्षितं ततस्ततो नूपुरवल्गुषिञ्चितैः विसर्पति हेमलतेव सा बभौ विलोकयन्ती निरवध्यमात्मनः पदं ध्रुवं चाव्यभिचारि सद्गुणं गन्धर्वयक्षासुर सिद्धचारण त्रैविष्टपेयादिषु नान्वविन्दत नूनं तपो यस्य न मन्युनिर्जयो ज्ञानं क्वचित्तत्र न सङ्घवर्जितं कश्चिन्महांस्तस्य न कामनिर्जयः स ईश्वरः किं परतो व्यपाश्रयः धर्मः क्वचित्तत्र न भूतसौहृदं
त्यागः क्वचित् तत्र न मुक्तिकारणं वीर्यं न पुंसोऽस्त्यजवेगनिष्कृतं न हि द्वितीयो गुणसङ्गवर्जितः क्वचित् चिरायुर्न हि शीलमङ्गलं क्वचित् तदप्यस्ति न वेद्यमायुषः यत्रोभयं कुत्र च सोऽप्यमङ्गलः सुमङ्गलः कश्चन काङ्क्षते हि माम् एवं विमृश्याव्यभिचारि सद्गुणैः वरं निजैकाश्रयतया गुणाश्रयं वौरे वरं सर्वगुणैरपेक्षितं रमामुकुन्दं निरपेक्षमीप्सितं तस्यां सधेश उशतीं नवकञ्जमालां माध्यन्मधुव्रतवरोतगिरोपगुष्टां तस्थौ निदाय निकटे तधुरस्वधाम सौरीडहासविकसन्नयनेन याता तस्याश्रियस्त्रिजगतो जनको जनन्या वक्षो निवासमकरोत्परमं विभूतेः श्रीः स्वाः प्रजाः सकरुणेन निरीक्षणेन यत्र स्थिताैधयतः साधिपतिं स्त्रिलोकान् शङ्खतूर्यमृदङ्गानां वादित्राणां पृथुस्वनः देवानुगानां सस्त्रीणां नृत्यतां गायतामभूत् ब्रह्मरुद्राङ्गिरो मुख्याः सर्वे विश्वसृजो विभुं ईडिरे विततैर्मन्त्रैः तल्लिङ्गैः पुष्पवर्षिणः प्रिया विलोकिता देवाः सप्रजापतयः प्रजाः शीलादिगुणसम्पन्नाः लेभिरे निर्वृतिं परां निस्सत्त्वालोलुपा राजन् निरुद्योगागतत्रपाः यदा चोपेक्षिता लक्ष्म्या बभूवुर्दैत्यदानवाः अतासीद्वारुणी देवी कन्या कमललोचना असुरा जगृहुस्तां वै हरेरानुमतेन ते अतो दधेर्मध्यमानात् काश्यपैरमृतार्दिभिः उदतिष्ठन् महाराज पुरुषः परमाद्भुतः दीर्घपीवरदोर्दण्डः कम्पुग्रीवो अरुणेक्षणः श्यामलस्तरुणः स्रग्भिः सर्वाभरणभूषितः पीतवासा महोरस्कः सुमृष्टमणिकुण्डलः स्निग्धकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतापूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः धन्वन्तरेरिति ख्यात आयुर्वेददृग्गिज्यभाक् तमालोक्यासुराः सर्वे कलशं चामृताभृतम् लिप्सन्तः सर्ववस्तूति कलशं तरसाहरन् नीयमाने असुरैस्तस्मिन् कलशे अमृतभाजने विषण्णमनसो देवा हरिं शरणमाययुः इति तद्धैन्यमालोक्य भगवान् भृत्यकामकृते मा किध्यतमितोर्तं वः साधयिष्ये स्वमायया मितः कलिरभूतेषां तदर्थे दर्शचेतसाम् अहं पूर्वं न त्वम् इति प्रभो देवास्वं भागमर्हन्ति ये तुल्यायाः सहेतवः सत्रयाः इवैतस्मिन्
येष धर्मः सनातनः इति स्वान् प्रत्यषेधन् वै दैतेया जातमत्सराः दुर्बलाः प्रबलान् राजन् गृहीतकलशान् मुहुः एतस्मिन्नन्तरे विष्णुः सर्वोपायविदीश्वरः योषिद्रूपमनिर्देश्यं दधार परमाद्भुतं प्रेक्षणीयोत्पलश्यामं सर्वावयवसुन्दरं समानकर्णाभरणं सुकपोलोन्नसान्ननं नवयौवननिर्वृत्त स्तनभारकृशोधरं मुखामोदानुरक्ताली जङ्कारोद्विग्नलोचनं बिभ्रत् स्वकेशभारेण मालामुत्पुल्लमल्लिकां सुग्रीवकण्ठाभरणं सुभुजाङ्गदभूषितं विरजाम्बरसंवीत नितम्भद्वीपशोभया काञ्च्या प्रविलस्वल्गु चलच्चरणनूपुरं सौरीडस्मितविक्षिप्त भ्रूविलासावलोकनैः दैत्ययूतपचेतस्सु काममुद्दीपयन्मुहुः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे भगवन्मायोपलम्भनं नाम अष्टमोऽध्यायः। ॐ श्रीकृष्णाय तुभ्यं नमः। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः। इति श्रीमद्भागवतमहापुराणम् अष्टमस्कन्धः अथ नवमोऽध्यायः। श्रीशुक उवाच तेन्योन्यतो असुरः पात्रं हरन्तस्त्यक्तसौहृदाः क्षिपन्तो दस्युधर्मान् आयान्तिं ददृशु स्त्रियम् अहो रूपमहो धाम अहो अस्या नवं वयः इति ते तामभिद्रुत्य पप्रच्युर्जातहृच्छयाः का त्वं कञ्चपलाशाक्षी कुतो वा किं चिकीर्षसि कस्यासि वद वामोरु मत्नन्तीव मनांसिनः न वयं त्वामरैर्दैत्यैः सिद्धगन्धर्वचारणैः नास्पृष्टपूर्वां जानीमो लोकेशैश्च कुतो नृभिः नूनं त्वं विधिना सुब्रूः प्रेषितासि शरीरिणां सर्वेन्द्रियमनःप्रीतिं विदातुं सघृणेन किं सा त्वं न स्पर्धमानानाम् एकवस्तुनिमानिनी ज्ञातीनां बद्धवैराणां संविदत्स्व सुमध्यमे वयं कश्यपदायाधा भ्रातरः कृतपौरुषाः विभजस्व यथा न्यायं नैव भेदो यथा भवेत् इत्युपामन्त्रितो दैत्यैः मायायोषिद्वपुर्हरिः प्रहस्य रुचिरापाङ्गैः निरीक्षन्निदमब्रवीत्। श्रीभगवानुवाच कथं कश्यपदायाधाः पुंश्चल्या मयि सङ्गताः विश्वासं पण्डितो जातु कामिनीषु नयातिः सालावृकानां स्त्रीणां च स्वैरिणीनां सुरद्विषः सख्यान् यावोरनित्यानि नूत्नं नूत्नं विचिन्वताम्। श्रीशुक उवाच इति ते क्ष्वेलितैस्तस्या आश्वस्तमनसो असुराः जगसुर्भावगम्भीरं ददुश्चामृतभाजनं
ततो गृहीत्वामृतभाजनं हरिः बभाषयेष स्मितशोभया गिरा यद्यभ्युपेतं क्व च साध्वसाधु वा कृतं मया वो विभजे सुतां इमां इत्यभिव्याहृतं तस्या आकर्ण्यासुरपुङ्गवाः अप्रमाणविदस्तस्याः तत्तथेत्यन्वमंसत अतोपोक्ष्यकृतस्नाना हुत्वा च हविषानलं दत्त्वा गोविप्रभूतेभ्यः कृतस्वस्न्ययना द्विजैः यतोपजोषं वासांसि परिदायाहतानि ते कुशेषु प्राविशन् सर्वे प्रागग्रेष्वभिभूषिताः प्राङ्मुखेषु उपविष्टेषु सुरेषु धितिजेषु च धूपामोदितशालायां जुष्टायां माल्यदीपकैः तस्यां नरेन्द्रकरभोरुरुषद्धुकूलश्रोणीतटाल सघतिर्मदविह्वलाक्षी सा कूज्जति कनकनूपुरशिञ्जितेन कुम्भस्तनीकलशपानिरता विवेश तां श्रीसखीं कनककुण्डलचारुकर्ण नासा कपोलवदनां परदेवताख्यां संवीक्ष्य सम्मुमुहुर्वुत्स्मितवीक्षणेन देवासुराविगलितस्तनपट्टिकान्ताम् असुराणां सुधाधानं सर्पाणाम् इव दुर्नयं मत्वा जातिनृशंसानां न तां व्यभजतच्युतः कल्पयित्वा पृथक् पङ्क्तिः उभयेषां जगत्पतिः तांश्चोपवेशयामास स्वेषु स्वेषु च पङ्क्तिषु दैत्यान् गृहीतकलशो वञ्चयन् उपसञ्चरैः दूरस्तान् पाययामास जरामृत्युहरां सुधां ते पालयन्तः समयमसुराः स्वकृतं नृप तूष्णीम् आसन् कृतस्नेहाः स्त्रीविवादजुगुप्सया तस्यां कृतातिप्रणयाः प्रणयापायकातराः बहुमान् येन चाबद्धा नोचुः किञ्चन विप्रियं देवलिङ्गप्रतिच्छन्नः स्वर्भानुर्देव संसदि प्रविष्टः सोममभिपत् चन्द्रार्काभ्यां च सूचितः चक्रेण क्षुरधारेण जगारपिबधः शिरः हरिस्तस्य कबन्धस्तु सुदया प्लावितोपतत् शिरस्त्वामरतां नीतम् अजोग्रहमचीकृपत् यस्तु पर्वणि चन्द्रार्घौ अभिधावति वैरधीः पीतप्राये अमृते देवैः भगवान् लोकभावनः पश्यतामसुरेन्द्राणां स्वं रूपं जगृहे हरिः एवं सुरासुरगणाः समदेशकाल हेद्वर्तकर्ममतयोऽपि फले विकल्पाः तत्रामृतं सुरगणाः फलमञ्जसापुः यत्पादपङ्कजरजश्रयणान् दैत्याः यत्युज्यते असुवसुकर्म मनोवचोभिः देहात्मजादिषु नृभिस्तदसत् पृथक्त्वात् तैर्येव सद्भवति यत्क्रियते अपृथक्त्वात् सर्वस्य तद्भवति मूलनिषेचनं यत् ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे अमृतमदने नवमोऽध्यायः। ॐ श्रीकृष्णाय तुभ्यं नमः।